मत्स्यपुराणम् अष्टसप्तत्यधिकशततमोऽध्यायः। कालनेमे सार्वात्म्ये भूतत्वेऽपि विपरीतेन कर्मणा वेदो धर्मः क्षमा सत्यम् श्रेष्ठेमे पञ्चतं नाभ्यवर्तन्त तेषामनुपस्थानात् सक्रोधो दानवेश्वरो वैष्णवं पदमन्विच्छन्नारायणान्तिकं जगाम। मत्स्य उवाच पञ्चतं नाभ्यवर्तन्त विपरीतेन कर्मणा वेदो धर्मक्षमा सत्यं श्रेष्ठ नारायणाश्रया सत्येषाम् अनुपस्थानात् सक्रोधो दानवेश्वरः वैष्णवं पदमन्विच्छन् ययो नारायणान्तिकम् स ददर्श सुपर्णस्थं शङ्खचक्रगदाधरम् दानवानां विनाशाय भ्रामयन्तं गदां शुभां सज्जलाम्भोधसदृशं विद्युत्सदृशवाससम् स्वारूढं स्वर्णपक्षाढ्यं शिक्किनं काश्यपं खगम् दृष्ट्वा दैत्ये विनाशाय रणे स्वस्थम् अवस्थितम् दानवो विष्णुमक्षोभ्यं बभाषे क्षुब्धमानसः अयं स रिपुरस्माकं पूर्वेषां प्राणनाशनः अर्णवावासिनश्चैव मधोर्वैकैटभस्य च अयं स विग्रहोऽस्माकम् आशाम्य किल कथ्यते अनेन संयुगेष्वद्य दानवा बहवो हताः अयं स निर्घृणो लोके स्त्रीबालनिरपत्रपः येन दानवनारीणां सीमन्तोद्धरणं कृतम् अयं स विष्णुर्देवानां वैकुण्ठश्च दिवौकसाम् अनन्तभोगिनामप्सु स्वपन्नाद्य स्वयंभुवः अयं स नाथो देवानामस्माभिर्व्यथितात्मनाम् अस्य क्रोधं समासाद्य हिरण्यकशिपुर्हतः अस्य छायामुपाश्रित्य देवामखमुखे श्रिताः आज्यं महर्षिभिर्दत्तम् अश्नुवन्ति विधौहुतम् अयं स निधने हेतुः सर्वेषाममरद्विषाम् यस्य वक्त्रं प्रविष्टानि कुलान्यस्माकमावे अयं स किल युद्धेषु सुरार्थे त्यक्तजीवितः सवितुस्तेजसा तुल्यं चक्रं क्षिपते शत्रुषु अयं स कालो दैत्यानां कालभूत समास्थितः अतिक्रान्तस्य कालस्य फलं प्राप्स्यति केशवः दिष्ट्येदानीं समक्षं मे विष्णुरेष समागतः
अद्य मद्बाहो निष्पिष्टो मामेव प्रणयिष्यति यास्याम्यपचितिं दृष्ट्या पूर्वेषामद्य संयुगे इमं नारायणं हत्वा दानवानां भयावहम् क्षिप्रमेव हनिष्यामि रणे मरगणांस्ततः जात्यन्तरगतोऽप्येष बाधत्ते दानवान्मृधे एषोऽनन्तः पुरा भूत्वा पद्मनाभ इति श्रुतः जघाने कार्णवे घोरे तावुभौ मधुकैटभो द्विधा भूतं वपुः कृत्वा सिंहस्यार्धं नरस्य च पितरं मे जघानैको हिरण्यकशिपुं पुरा शुभं गर्भमधत्तैनम् अदितिर्देवतारणिः त्रीन् लोकानोज्जहारैकः क्रममाणस्त्रिभिक्रमैः भूयस्त्विदानीं सङ्ग्रामे सम्प्राप्ते तारकामये मया सह समागम्य सह देवैर्विनङ्क्ष्यति एवमुक्त्वा बहुविधं क्षिपन्नारायणं रणे वाग्भिरप्रतिरूपाभिर्युद्धमेवाभ्यरोचयत् क्षिप्यमाणो सुरेन्द्रेण न चुकोप गदाधरः क्षमाबलेन महता सस्मितं चेदमब्रवीत् अल्पं दर्पबलं दैत्ये स्थिरमक्रोधजं बलम् हतस्त्वं दर्पजैर्दोषैर्हित्वा यद्भाषसे क्षमाम् अधीरस्त्वं मम मतो धिगेतत्तव वाग्बलम् न यत्र पुरुषा सन्ति तत्र गर्जन्ते योषितः अहं त्वां दैत्ये पश्यामि पूर्वेषां मार्गगामिणम् प्रजापतिकृतं सेतुं भित्त्वा स्वस्ति मान् व्रजेत् अद्य त्वां नाशयिष्यामि देवव्यापारघातकम् स्वेषु स्वेषु च स्थानेषु स्थापयिष्यामि देवताः एवं ब्रुवते वाक्यं तु मृधे श्रीवत्सधारिणी जहासदानवक्रोधाद्धस्तांश्चक्रे सह युधान् स बाहुशतमुद्यम्ये सर्वास्त्रग्रहणं रणे क्रोधाद्विगुणरक्ताक्षो विष्णुं वक्षस्य ताडयत् दानवाश्चापि समरे मयत्तारपुरोगमाः उद्यतयुधनिस्त्रिंशा विष्णुमभ्यद्रवन् रणे सत्ताड्यमाणोऽतिबलैर्दैत्यैः सर्वोद्यतयुधैः न चचाल ततो युद्धे कम्पमान एवाचलः संसक्तश्च सुपर्णेन कालनेमी महासुरः सर्वप्राणेन महतीं गदामुद्यम्य बाहुभिः
घोरां ज्वलन्तीं मुमुचे संरब्धो गरुडोपरि कर्मणा तेन दैत्यस्य विष्णोर्विस्मयमाविशत् यदा तेन सुपर्णस्य पातिता मूर्ध्नि सा गदा सुपर्णं व्यतीतं दृष्ट्वा क्षतं च वपुरात्मनः क्रोधसंरक्तनयनो वैकुण्ठश्चक्रमाददे व्यवर्धत स वेगेन सुपर्णेन समं विभुः भुजाश्चास्य व्यवर्धन्त व्याप्नुवन्तो दिशो दश प्रदिशश्चैव खङ्गां वै पूरयामास केशवः ववृधे च पुनर्लोकान् क्रान्तुकामा इवौजसा तर्जनाय सुरेन्द्राणां वर्धमानं नभस्थले ऋषयश्चैव गन्धर्वास्तुष्टुर्मधुसूदनम् सर्वान् किरीटेन लिहन् साभ्रमम्बरमम्बरैः पद्भ्याम् आक्रम्य वसुधां दिशप्रच्छाद्य बाहुभिः स सूर्यकरतुल्याभं सहस्रारमरिक्षयम् दीप्ताग्निसदृशं घोरं दर्शनेन सुदर्शनम् सुवर्णरेणुपर्यन्तं वज्रनाभं भयावहम् मेदोस्तिमज्जारुधिरैः सिक्तं दानवसम्भवैः अद्वितीये प्रहरणं क्षुरपर्यन्तमण्डलम् स्नग्धाममालाविततं कामगं कामरूपिणं स्वयं स्वयं भुवा सृष्टं भयदं सर्वविद्विषाम् महर्षिरोषैराविष्टं नित्यमाहवदर्पितम् क्षेपणाद्यस्य मुह्यन्ते लोकासस्तानुजङ्गमाः क्रव्यादानि च भूतानि तृप्तिं यान्ति महामृदे तदप्रतिमकर्मोग्रं समानं सूर्यवर्चसा चक्रमोद्यम्य समरे क्रोधदीप्तो गदाधरः स मुष्णन् दानवं तेजः समरे स्वेन तेजसा चिच्छेदबाहुं चक्रेण श्रीधरकालनेमिनः तच्च वक्त्रशतं घोरं साग्निपूर्णाट्टहासि वै तस्य दैत्यस्य चक्रेण प्रममाथ बलद्धरिः सच्छिन्नबाहोर्विशिरान्न प्राकम्पत दानवः कबन्धोऽवस्थितसङ्ख्ये विशाख इव पादपः संवितत्ये महापक्षो वायो कृत्वा समं जवम् उरसपातयामास गरुडकालनेमिनम् स तस्य देहो विमुखो विबाहुकात्परिभ्रमन् निपपात दिवं त्यक्त्वा क्षोभयन् धरणीतलम्
तस्मिन् निपतिते दैत्ये देवा सर्षे गणास्तदा साधु साध्विते वैकुण्ठं समेता प्रत्यपूजयन् अपरे ये तु दैत्याश्च युद्धे दृष्टपराक्रमाः ते सर्वे बाहुभिर्व्याप्ता न शेकुश्चलितुं रणे कांश्चित् केशेषु जग्राह कांश्चित् कण्ठेषु पीडयन् चकर्ष कस्यचिद्वक्त्रं मध्ये गृह्णादतः परम् ते गदा चक्रनिर्दग्धा गतसत्त्वा गतासवः गगनाद् भ्रष्ट सर्वाङ्गा निपेतुर्धरणीतले तेषु दैत्येषु सर्वेषु हतेषु पुरुषोत्तमः तस्थौ शक्रप्रियं कृत्वा कृतकर्मा गदाधरः तस्मिन् विमर्दे संग्रामे निवृत्ते तारकामये तं देशमाजगामाशु ब्रह्मालोकपितामहः सर्वैर्ब्रह्मर्षिभिः सार्धं गन्धर्वाप्सरसां गणैः देवदेवो हरिं देवं पूजयन् वाक्यमब्रवीत् कृतं देव महत्कर्म सुराणां शल्यमुद्धृतम् वधेनानेन दैत्यानां भयं च परितोषिताः योऽयं त्वया हतो विष्णो कालनेमिर्महासुरः त्वमेकोऽस्य मृधे हन्ता नान्ये कश्चन विद्यते येष देवान् परिभवां लोकांश्च सचराचरान् ऋषीणां कदनं कृत्वा मामपि प्रतिगर्जति तदनेन तवाग्र्येण परितुष्टोऽस्मि कर्मणा यदयं कालकल्पस्तु कालनेमिर्निपातितः तदा गच्छस्व भवनं गच्छामि दिवमुत्तमम् ब्रह्मर्षयस्त्वां तत्रस्थाः प्रतीक्षन्ते सदोगताः कं चाहं तव दास्यामि वरं वरवताम्बर सुरेष्वथ च दैत्येषु वराणां वरदो भवान् निर्यातयैतस्त्रिलोक्यं स्वीतं निहत कण्टकम् अस्मिन्नेव मृदे विष्णो शक्राय सुमहात्मने एवमुक्तो भगवता ब्रह्मणा हरिरव्ययः देवाञ्चक्रमुखान् सर्वान् उवाच शुभया गिरा विष्णुरुवाच शृण्वन्तु त्रिदश सर्वे यावन्तोऽत्र समागताः श्रवणावहितैः श्रोत्रैः पुरस्कृत्य पुरन्दरम् अस्माभिः समरे सर्वे कालनेमि मुखाहताः दानवा विक्रमोपेताः शक्रादपि महत्तराः अस्मिन् महति संग्रामे दैत्यानां
ते यौ द्वौ विनिसृतौ विरोचनश्च दैत्येन्द्रः स्वर्भाणुश्च महाग्रहः स्वां दिशं भजतां शक्रो दिशं वरुण एव च यां यां यमपालयिताम् उत्तरां च धनाधिपः वृक्षैः सह यथा योगं गच्छतां चैव चन्द्रमाः अब्धमृतुमुखे सूर्यो भजतामयनैः सह आज्यभागा प्रवर्तन्तां सदस्यैरभिपूजिताः हूयन्तामग्नयो विप्रैर्वेददृष्टेन कर्मणा देवाश्चाप्यग्निहोमेन स्वाध्यायेन महर्षयः श्राद्धेन पितरश्चैव तृप्तिं यान्तो यथा सुखम् वायुश्चरतु मार्गस्थस्त्रिधा दीप्यतु पावकः त्रींस्तु वर्णांश्च लोकांस्त्रीन् तर्पयंश्चात्मजैर्गुणैः क्रतव सम्प्रवर्तन्तां दीक्षणीयैर्द्विजातिभिः दक्षिणाश्चोपपाद्यन्तां याज्ञिकेभ्यः पृथक् पृथक् गां तु सूर्यो रसान् समो वायुप्राणांश्च प्राणिषु तर्पयन्त प्रवर्तन्तां सर्व एव स्वकर्मभिः यथा वदानो पूर्वेण महेन्द्रमलयोद्भवाः त्रैलोक्यमातरः सर्वाः समुद्रं यान्तु सिन्धवः दैत्येभ्यस्त्यज्य तम्भिश्च शान्तिं व्रजत देवताः स्वस्तियोस्तु गमिष्यामि ब्रह्मलोकं सनातनम् स्वगृहे स्वर्गलोके वा सङ्ग्रामे वा विशेषतः विश्रम्भो न मन्तव्यो नित्यं क्षुद्रा हि दानवाः छिद्रेषु प्रहरन्त्येते न तेषां संस्थितिर्ध्रुवा सौम्यानां ऋजुभावानां भवतामार्जवं धनम् एवमुक्त्वा सुरगणान् विष्णुसत्यपराक्रमः जगाम ब्राह्मणा सार्धं स्वलोकं तु मायशाः एतदाश्चर्यमभवत् सङ्ग्रामे तारकामये दानवानां च विष्णोश्च यन्मां त्वं परिपृष्टवान् दानवानां च विष्णोश्च यन्मां त्वं परिपृष्टवान् इति श्रीमत्स्ये महापुराणे पद्मोद्भवप्रादुर्भावसङ्ग्रामो नामाष्टसप्तत्यधिकशततमोऽध्यायः।